श्रीमद्भागवते पंचमस्कन्धे अथ चतुर्दशोऽध्यायः सहोवाच यहेश देहात्ममानिनां सत्त्वादिगुणविशेषविकल्पितकुशलाकुशलसमवहारविनिर्मितविविधदेहावलिभिः वियोगसंयोगाद्यनादिसंसारानुभवस्य द्वारभूतेन षडिन्द्रियवर्गेण तस्मिन् दुर्गाद्भवदसुगमे अध्वन्यापतित ईश्वरस्य भगवतो विष्णुर्वशवर्तिन्या मायया जीवलोकोऽयं यथा वणिक्सार्थोऽर्थपर स्वदेहनिष्पादितकर्मानुभवस्मशानवदशिवतमायां संसाराटव्यां गतो नाध्यापि विफलबहुप्रतियोगे हस्तत्तापोपशमनीं हरिगुरुचरणारविन्दमधुकरानुपदवीम् अवरुन्धे यस्यां मुखवा एते षडिन्द्रियनामानः कर्मणा दस्यवयेव ते तद्यथा पुरुषस्य धनं यत्किञ्चिद्धर्मोपैकं बहुकृच्छ्रादिगतं साक्षात् परमपुरुषाराधनलक्षणो योऽसौ धर्मस्थं तु साम्पराय उदाहरन्ति तद्धर्म्यं धनं दर्शनस्पर्शनश्रवणास्वादन अवघ्राणसङ्कल्पव्यवसाय गृहग्राम्योपभोगेन पुनाथस्याचितात्मनो यथा सार्थस्य विलुम्पन्ति अथ च यत्र कौटुम्बिका दारापत्यादयो नाम्ना कर्मणा मृगसृगाला एवानिच्छतोऽपि कदर्यस्य कुटुम्बिन उरणकवत्संरक्ष्यमाणं मिषतोऽपि हरन्ति यथा ह्यनुवत्सरं कृष्यमाणम् अप्यदग्धबीजं क्षेत्रं पुनरेवावपनकाले गुल्मतृणवीरुद्भिः गह्वरमिव भवत्येवमेव गृहाश्रमः कर्मक्षेत्रं यस्मिन्न हि कर्माण्युत्सीदन्ति यदयं कामकरण्डयेश आवसतः तत्र गतो दंशमशकसमापसदैः मनुजैः शलभशकुन्ततस्करमूषकादिभिः उपरुध्यमानबहिःप्राण क्वचित् परिवर्तमानोऽस्मिन् अध्वन्यविद्याकामकर्मभिः उपरक्तमनसानुपपन्नार्थं नरलोकं गन्धर्वनगरम् उपपन्नमिति मिथ्यादृष्टिरनुपश्यति तत्र च क्वचित् आतपोदकनिभान् विषयानुपधावति पानभोजनव्यवायादिव्यसनलोलुपः क्वचिच्चाशेषदोषनिषदनम् पुरीशविशेषं तद्वर्णगुणनिर्मितमतिः सुवर्णमुपादित्सत्यग्निकामकातर इवोल्मुकपिशाचम् अथ कदाचित् निवासपानीय द्रविणाद्य अनेकात्मोपजीवनाभिनिवेश एतस्यां संसाराटव्याम् इतस्तत परिधावति क्वचिच्च वात्यौपम्यया प्रमदया रोगमारोपितस्तत्कालरजसा रजनीभूत इवासाधुमर्यादो रजस्वलाक्षोऽपि दिग्देवता अतिरजस्वलमतिर्न विजानाति क्वचित् सकृत् अवगतविषयवैतथ्य स्वयं पराभिज्ञानेन विभ्रंशितस्मृतिस्तयैव मरीचितो यप्रायां स्थाने वा विधावति क्वचित् उलूकझिल्लीस्वनवत् अतिपरुषरभसाटोपं प्रत्यक्षं परोक्षं वारिपुराजकुलनिर्भर्त्सितेनातिव्यदितकर्णमूलहृदयः स यदा दुग्धपूर्वसुकृतस्तदा कारस्करकाकतुण्डाद्यपुण्यद्रुमलता विशोदपानवत्
उभयार्थशून्यद्रविणान् जीवन्मृतान् स्वयं जीवन्म्रियमाण उपधावति। एकदा सत्प्रसङ्गान् निकृतमतिः युदकस्रोतस्खलनवत् उभयतोऽपि दुःखदं पाखण्डमभियाति। यदा तु परबाधयान्द आत्मनेनोपनमति तदा हि पितृपुत्रबर्हिष्मतः पितृपुत्रान् वास खलु भक्षयति। क्वचिदासाद्य गृहम् दाववत् प्रियार्थविदुरमसुखोदर्कम् शोकाग्निना दह्यमानो भृशम् निर्वेदमुपगच्छति। क्वचित्कालविषमितराजकुलरक्षसापहृतप्रियतम धनासुप्रमृतक इव विगत जीवलक्षण आस्ते। कदाचिद्मनोरथो भगत पितृपिता महाद्यसत्सदिति स्वप्न निर्वृतिलक्षणमनुभवति। क्वचिद्गृहाश्रमकर्मचोदनातिभरगिरिम् आरुरुक्षमाणो लोकव्यसनकर्षितमनाः कण्ठकशर्कराक्षेत्रम् प्रविशन् निवसीदति। क्वचिच्चतुस्सहेन कायाभ्यन्तरवह्निना गृहीतसारः स्वकुटुम्बाय क्रुध्यति। स एव पुनर्निद्रा जगर गृहीतोऽन्धे तमसि मग्नः शून्यारण्य इव शेते नान्यत् किञ्चन वेद शव इवापविद्धः। कदाचिद्भग्नमानदंष्ट्रो दुर्जनदन्तशूकैः अलब्ध निद्राक्षणो व्यतित हृदयेनानुक्षीयमाण विज्ञानोऽन्धकूपेन्धवत्पतति। कर्हि स्वचित्काममधुलभान् विचिन्वन् यदा परदारपरद्रव्याणि अवरुन्धानो राज्ञा स्वामिभिर्वा निहतः पतत्यपारे निरये। अत च तस्मादुभयथापि हि कर्मास्मिन् आत्मनः संसारावपनम् उदाहरन्ति। मुक्तस्ततो यदि बन्धाद्देवदत्त उपाच्छिनत्ति तस्मादपि विष्णुमित्र इत्यनवस्थितिः। क्वचिच्च शीतवातादनेकादिदैविकभौतिकात्मीयानां दशानां प्रतिनिवारणे कल्पो दुरन्तचिन्तया विषण्ण आस्ते। क्वचिन्मितो व्यवहरन् यत्किञ्चिद्धनमन्येभ्यो वा काकिनिकामात्रम् अप्यपहरन् यत्किञ्चिद्वा विद्वेषमेति वित्तशाट्यात्। अध्वन्यमुष्मिन्निम उपसर्गास्तथा सुखदुःखरागद्वेषभयाभिमान प्रमादोन्मादशोकमोहलोभ मात्सर्य ईशावमान क्षुत्पिपासादिव्याधिजन्मजरामरणादयः क्वापि देवमायया स्त्रिया भुजलतोपगूढप्रस्कन्नविवेकविज्ञानो यद्विहारगृहारम्भाकुलहृदयस्तद् आश्रयावसक्तसुतदुहितृक्कलत्र भाषितावलोकविचेष्टितापकृतहृदय आत्मानम् अजितात्मा पारेन्दे तमसि प्रहिणोति। कदाचिदीश्वरस्य भगवतो विष्णोश्चक्रात् परमाण्वादिद्विपरार्धापवर्गकालोपलक्षणात् परिवर्तितेन वयसारम्भसा हरत आब्रह्म तृणस्तम्भादीनां भूतानाम् अनिमिषतो मिषतां वित्रस्तद्हृदयस्तमेवेश्वरं कालचक्रनिजायुधं साक्षात् भगवन्तं यज्ञपुरुषम् अनादृत्य पाखण्डदेवताः कङ्कग्रद्रबकवटप्राया आर्यसमयपरिहृताः साङ्केत्येनाभिदत्ते। यदा पाखण्डिभिरात्मवञ्चितैस्तैरुरुवञ्चितो ब्रह्मकुलं समावसंस्तेषां शीलमुपनयनादि
श्रौतस्मार्तकर्मानुष्ठानेन भगवतो यज्ञपुरुषस्याराधनमेव तत् अरोचयन् शूद्रकुलं भजते निगमाचारे शुद्धितो यस्य मिथुनी भावः कुटुम्बभरणं यथा वानरजातेः तत्रापि निरवरोधस्वैरेण विहरन् अतिकृपणबुद्धिः अन्योन्यमुखनिरीक्षणादिना ग्राम्यकर्मणैव विस्मृतकालावधिः क्वचिद्रुमवद् ऐहिकार्थेषु गृहेषु रंस्यन् यथा वानरः सुतदारवत्सलो व्यवायक्षणः एवमध्वन्यवरुन्धानो मृत्युगजभयात्तमसि गिरिकन्दरप्राये क्वचिच्छीतवाताद्यनेकदैविकभौतिकात्मीयानां दुःखानां प्रतिनिवारणे कल्पो दुरन्तविषयविषण्ण आस्ते क्वचिन्मितो व्यवहरन् यत्किञ्चिद्धनमुपयाति वित्तशाट्येन क्वचिच्छीणधनशय्यासनाशनाद्युपभोगविहीनो यावद् अप्रतिलब्धमनोरथोपगतादाने अवसितमतिः ततस्ततोऽवमानादीनि जनादभिलभते एवं वित्तव्यतिशङ्गविवृद्धवैरानुबन्धोऽपि पूर्ववासनयामित उद्वहत्यथापवहति एतस्मिन् संसाराध्वनि नानाक्लेशोपसर्गबाधित आपन्नविपन्नो यत्र यस्तमुहवावेतरस्तत्र विसृज्य जातं जातमुपादाय शोचन् मुह्यन् बिभ्यद्विवदन् क्रन्दन् संहृष्यन् गायन्नह्यमानः साधुवर्जितो नैवावर्ततेऽद्यापि यत आरब्ध एष नरलोकसार्थो यमध्वनः पारमुपदिशन्ति यदिदं योगानुशासनं न वा एतद् अवरुन्धते यन्यस्तदण्डामुनय उपशमशीला उपरतात्मानः समवगच्छन्ति यदपि दिगिभजयिनो यज्विनो ये वै राजर्षयः किं तु परं मृदे शैरन्नस्यामेव ममेयमिति कृतवैरानुबन्धायां विसृज्य स्वयम् उपसंहृताः कर्मवल्लीम् अवलम्ब्य तत आपदः कथञ्चित् नरकाद्विमुक्त पुनरप्येवं संसाराध्वनि वर्तमानो नरलोकसार्थम् उपयाति एवमुपरिगतोऽपि तस्येदमुपगायन्ति आर्षभस्येह राजर्षेः मनसापि महात्मनः नानुवर्त्मार्हति नृपो मक्षिकेव गरुत्मतः यो दुस्त्यजान् दारसुतान् सुहृद्राज्यं हृदि स्पृशः जहौ युवैव मलवद् उत्तमश्लोकलालसः यो दुस्त्यजान् क्षितिसुतस्वजनार्थधारान् प्रार्थ्यां श्रियं सुरवरैः सदयावलोकां नैचन्द्रपस्तदुचितं महतां मधुद्विट् सेवानुरक्तमनसामभवोऽपि फल्गुः यज्ञाय धर्मपतये विधिनैपुणाय योगाय सांख्यशिरसे प्रकृतीश्वराय नारायणाय हरये नम इत्युदारं हास्यन् मृगत्वमपि यः समुदा जहार यैदं भागवत सभाजितावदात् गुणकर्मणो राजर्षेः भरतस्यानुचरितं स्वस्त्ययनम् आयुष्यं धन्यं यशस्यं स्वर्ग्यापवर्ग्यं वानुशृणोति आख्यास्यति अभिनन्दति च सर्वा एवाशिष आत्मनः आशास्तेन काञ्चन परत इति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्दे भरतोपाख्याने पारोक्षविवरणं नाम चतुर्दशोऽध्यायः।